औदुम्बरपादुकास्तोत्रं वन्दे वाग्मनसातितं निर्गुणं सगुणं गुरुं दत्तमात्रेयमानन्दकन्दं भक्तिष्टपूरकं नमामि सततं दत्तम् औदुम्बरनिवासिनं यतीन्द्ररूपं च सदा निजानन्दप्रबोधनम् कृष्णा यदग्रे भुवने शनिविद्यानिधिस्तथा औदुम्बराः कल्पवृक्षाः सर्वतः सुकदा सदा भक्तबृन्दान् दर्शनतः पौरुषार्थचतुष्टयं ददाति भगवान् भूमा सच्चिदानन्दविग्रहः जागर्तिगुप्तरूपेणा गोप्ताध्यानसमाधितः ब्रह्मानन्दब्रह्म बृन्दं ब्रह्म सुखं ददादिसमदृष्टः कृष्णा तृष्णा हरा यत्र सुखदा भुवनेश्वरी यत्र मोक्षधरार्दर्ता पादुका तां नमाम्यहम् पादुकारूप्यतिराट् श्रीनृसिंहसरस्वती राजते राजराजश्री दत्तश्रीपादवल्लभः नमामि गुरुमूर्ते तं तापत्रय हरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् करवीरस्तविदुषा मूढपुत्रं विनन्दितं छिन्नजिह्वां बुदं चक्रे तद्वन्मयि कृपां कुरु इति श्रीमत्परमहंसपरिव्राजकाचार्या श्रीवासुदेवानन्दसरस्वतीविरचितम् औदुम्बरपादुकास्तोत्रं सम्पूर्णम्